श्री गुरुभ्यो नमः। वंदे वेदांत देशिकम्। पूर्वभागे त्रयोदश श्लोके इदमिदानीमेव यौवनावस्थां प्रविष्टस्य युवकस्य स्वरूपवर्णनम् अखिलान् अवलोकयामि कालान् इत्यारभ्यमाणे पूर्वश्लोके उक्त्वा तस्यैव नवयुवकस्य सुंदर सुमनोहर रूपं मम चित्ते केन शिल्पिना लिखितमिति विस्मितः कविरत्र चित्ताकर्षकस्य अस्य रूपवर्णनम् एकत्र न केनापि वर्णयितुं योग्यम् अर्थात् पूर्वश्लोके अभिलापक्रमदूरम् इति प्रतिपाद्यपि अस्यैव प्रपञ्चनम् अग्रिमश्लोकेऽपि कर्तुं प्रयतते कविः इत्यत्र विशेषः श्लोकः इत्थं वर्तते। हृदि मुक्त श्रीखंड मंडन लिखित केन ममैष शिल्पिना मदनातुरवल्लवांगना वदनाम्बोज दिवाकरो युवा। आदौ पद विभागं पश्यामो वयं। मुग्ध शिखंड मंडनः मदन आतुर वल्लवांगना वदन अंभोज दिवाकरः युवा एषः मम हृदि केन शिल्पिना लिखितः। प्रतिपदार्थः मुग्धः मोहयति इति मुग्धशब्दस्य अर्थः सुंदरः इति भावः। शिखण्डः मयूरपिच्छः मण्डनं भूषणम् आहत्य सुन्दरसुमनोहरमयूरपिच्छः अलङ्कारः यस्य सः इत्यर्थो भवति। मदनातुराः मदनेन कामेन आतुराः पीडिताः वल्लवाङ्गनाः गोपिकाः वदनं मुखम् अम्भोजम् अर्थात् पद्मम् तादृशं पद्मं प्रति दिवाकरः दिवं करोति इति दिवाकरः सूर्यः युवा नवयुवकः एषः अयम् अर्थात् मत्पुरतः विद्यमानः इति भावः गम्यते। मम मदीये हृदि मनसि अथवा चित्ते केन शिल्पिना केन चित्रकारेण लिपिकारेण वा लिखितः आरचितः। तात्पर्यं श्लोकेस्मिन् कविः स्वस्य चित्ते आलिखितं भगवत्स्वरूपं स्मरन् तादृशं दिव्यं वर्णनातीतं रूपं चक्षुरादि इन्द्रियैः ग्रहीतुम् अशक्यं यद्रूपं तत् मन्मनसि अथवा चित्ते केन लिखितमिति विस्मितः। स्वरूपवर्णनातीतं चेदपि तदेव वर्णयन् मुग्धमनोहरमयूरपिच्छेन अलङ्कृतरूपः विरहबाधया परितप्यमाणानां गोपिकास्त्रीणां वदनानि तानि एव पद्मानि। यदि स्त्रीणां वदनानि पद्मानि चेत् तानि प्रति दिवाकरः अयं सूर्यः अयं तादृशः युवा तादृशः एषः मदीये चित्ते केन लिखितः इत्यर्थः। अत्र नैके विशेषाः। प्रथमस्तावत् चित्तस्य चाञ्चल्यं लोकप्रसिद्धं। चित्रलेखनाय स्थिरवस्तुनः पटलस्य अपेक्षा भवति अर्थात् पटलं स्थिरं चेदेव तत्र चित्ररचना सम्भवति। किञ्च अत्यन्तचञ्चलचित्तनामके पटले एतादृशदिव्यरूपस्य रचना केन कृता इति विस्मयः। एवञ्च केन शिल्पिना इति पदप्रयोगात् येन केनापि अन्येन अर्थात् ब्रह्मादिना न शक्यते तेनैव स्वयं परमात्मना लिखितमिदं रूपं स्यात् इति भावः गम्यते। एवञ्च कं ब्रह्मा कञ्च सुखम् इत्यस्मात् कः स्वयं परमात्मा
कश्शब्देन परमात्मा उच्यते अतः तेनैव परमात्मना स्वयं रचितः इत्यर्थोपि सिद्ध्यति। लेखनावसरे पीडा तु साधारणविषयः किन्तु केन कः तस्य तृतीया विभक्तो केन इति भवति। केन शब्देन सुखम् इत्यर्थः कश्शब्देन उच्यते तर्हि केन इत्यनेन सुखेन इति अर्थः सिद्ध्यति। तादृश अर्थस्वीकारे सुखविशिष्टेन इत्यपि अर्थवर्णनं शक्यते। एतस्मात् आचार्यैः कीदृश भगवत् स्पर्शानुभवः प्राप्तः इति इदं ज्ञातुमलम्। अपरोपि कश्चन विशेषः एषः इति यः शब्दः प्रयुक्तः चित्तम् अन्तर्वर्ती भवति। तत्र लिखितं चित्रं पुरतः विद्यमानवस्तुनिर्देशोपकारकपदेन अर्थात् एष शब्देन निर्दिष्टं दृश्यते अस्मिन् श्लोके। अन्तर्लिखितोपि पुरोवर्ती इति भावः अत्र गम्यते अथवा आवृत्तचक्षुषा पश्यन्नस्मि यल्लिखितं तत्पश्यामि लेखकमपि पश्यामि इति अत्र विशेषः। अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते। स्वस्ति। निगमान्तमहादेशिकाय नमः। हृदि मुक्तशिखण्डमण्डनः लिखितः केन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वद।